गणेशाय नमः। श्री सरस्वती नमः। श्रीपादवल्लभ नरसिंह सरस्वती श्री गुरुदत्तात्रेयाय नमः। दत्तात्रेयं महात्मानं वरदं भक्तवत्सलं प्रपन्नार्तिहरं वन्दे स्मर्तृगामी समोवतु। दीनबन्धुं कृपासिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मर्तृगामी समोवतु। शरणागत दीनार्थ परित्राणपरायणं नारायणं विभुं वन्दे स्मर्तृगामी समोवतु। सर्वारक्तहरं देवं सर्वमङ्गलमङ्गलम् सर्वक्लेशहरं वन्दे स्मर्तृगामी समोवतु। ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदं वन्दे स्मर्तृगामी समोवतु। शोषणं पापपङ्कस्य जीवनं ज्ञानतेजसः तापप्रशमनं वन्दे स्मर्तृगामी समोवतु। सर्वरोगप्रशमनं सर्वपीडानिवारणम् विपदुद्धरणं वन्दे स्मर्तृगामी समोवतु। जन्म संसारबन्धघ्नं स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मर्तृगामी समोवतु। जयलाभयशग्राम धातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमं प्रपठेत् सकली भवेत्। श्रीगणेशाय नमः। श्री सरस्वती नमः। श्रीपादवल्लभ नरसिंह सरस्वती श्री गुरुदत्तात्रेयाय नमः। दत्तात्रेयं महात्मानं वरदं भक्तवत्सलं प्रपन्नार्तिहरं वन्दे स्मर्तृगामी समोवतु। दीनबन्धुं कृपासिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मर्तृगामी समोवतु। शरणागत दीनार्थ परित्राणपरायणं नारायणं विभुं वन्दे स्मर्तृगामी समोवतु। सर्वारक्तहरं देवं सर्वमङ्गलमङ्गलम् सर्वक्लेशहरं वन्दे स्मर्तृगामी समोवतु। ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदं वन्दे स्मर्तृगामी समोवतु। शोषणं पापपङ्कस्य जीवनं ज्ञानतेजसः तापप्रशमनं वन्दे स्मर्तृगामी समोवतु। सर्वरोगप्रशमनं सर्वपीडानिवारणम् विपदुद्धरणं वन्दे स्मर्तृगामी समोवतु। जन्म संसारबन्धघ्नं स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मर्तृगामी समोवतु। जयलाभयशग्राम धातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमं प्रपठेत् सकली भवेत्। श्रीगणेशाय नमः। श्री सरस्वती नमः। श्रीपादवल्लभ नरसिंह सरस्वती श्री गुरुदत्तात्रेयाय नमः। दत्तात्रेयं महात्मानं वरदं भक्तवत्सलं प्रपन्नार्तिहरं वन्दे स्मर्तृगामी समोवतु। दीनबन्धुं कृपासिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मर्तृगामी समोवतु। शरणागत दीनार्थ परित्राणपरायणं नारायणं विभुं वन्दे स्मर्तृगामी समोवतु। सर्वारक्तहरं देवं सर्वमङ्गलमङ्गलम् सर्वक्लेशहरं वन्दे स्मर्तृगामी समोवतु। ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदं वन्दे स्मर्तृगामी समोवतु। शोषणं पापपङ्कस्य जीवनं ज्ञानतेजसः तापप्रशमनं वन्दे स्मर्तृगामी समोवतु। सर्वरोगप्रशमनं सर्वपीडानिवारणम् विपदुद्धरणं वन्दे स्मर्तृगामी समोवतु। जन्म संसारबन्धघ्नं स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मर्तृगामी समोवतु। जयलाभयशग्राम धातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमं प्रपठेत् सकली भवेत्। श्रीगणेशाय नमः। श्री सरस्वती नमः। श्रीपादवल्लभ नरसिंह सरस्वती
श्रीगुरुदत्तात्रेयाय नमः। दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी समोवतु। दीनबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी समोवतु। शरणागतदीनार्थ परित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी समोवतु। सर्वानर्थहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी समोवतु। ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी समोवतु। शोषणम् पापपङ्कस्य जीवनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी समोवतु। सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी समोवतु। जन्म संसारबन्धघ्नम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी समोवतु। जयलाभयशक्राम धातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सकृती भवेत्। श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीपादवल्लभ नरसिंह सरस्वती श्रीगुरुदत्तात्रेयाय नमः। दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी समोवतु। दीनबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी समोवतु। शरणागतदीनार्थ परित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी समोवतु। सर्वानर्थहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी समोवतु। ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी समोवतु। शोषणम् पापपङ्कस्य जीवनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी समोवतु। सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी समोवतु। जन्म संसारबन्धघ्नम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी समोवतु। जयलाभयशक्राम धातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सकृती भवेत्। श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीपादवल्लभ नरसिंह सरस्वती श्रीगुरुदत्तात्रेयाय नमः। दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी समोवतु। दीनबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी समोवतु। शरणागतदीनार्थ परित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी समोवतु। सर्वानर्थहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी समोवतु। ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी समोवतु। शोषणम् पापपङ्कस्य जीवनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी समोवतु। सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी समोवतु। जन्म संसारबन्धघ्नम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी समोवतु। जयलाभयशक्राम धातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सकृती भवेत्। श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीपादवल्लभ नरसिंह सरस्वती श्रीगुरुदत्तात्रेयाय नमः। दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम्
प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी समोऽवतु दीनबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी समोऽवतु शरणागत दीनार्थ परित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी समोऽवतु सर्वारक्तहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी समोऽवतु ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी समोऽवतु शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी समोऽवतु सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी समोऽवतु जन्म संसारबन्धघ्नम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी समोऽवतु जयलाभयशक्राम धातुर्दत्तस्य यस्तमम् भोगमोक्षप्रदस्येमम् प्रपठेत् सकृती भवेत् श्रीगणेशाय नमः श्रीसरस्वत्यै नमः श्रीपादवल्लभ नरसिंह सरस्वती श्रीगुरुदत्तात्रेयाय नमः दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी समोऽवतु दीनबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी समोऽवतु शरणागत दीनार्थ परित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी समोऽवतु सर्वारक्तहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी समोऽवतु ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी समोऽवतु शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी समोऽवतु सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी समोऽवतु जन्म संसारबन्धघ्नम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी समोऽवतु जयलाभयशक्राम धातुर्दत्तस्य यस्तमम् भोगमोक्षप्रदस्येमम् प्रपठेत् सकृती भवेत् श्रीगणेशाय नमः श्रीसरस्वत्यै नमः श्रीपादवल्लभ नरसिंह सरस्वती श्रीगुरुदत्तात्रेयाय नमः दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी समोऽवतु दीनबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी समोऽवतु शरणागत दीनार्थ परित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी समोऽवतु सर्वारक्तहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी समोऽवतु ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी समोऽवतु शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी समोऽवतु सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी समोऽवतु जन्म संसारबन्धघ्नम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी समोऽवतु जयलाभयशक्राम धातुर्दत्तस्य यस्तमम् भोगमोक्षप्रदस्येमम् प्रपठेत् सकृती भवेत् श्रीगणेशाय नमः श्रीसरस्वत्यै नमः श्रीपादवल्लभ नरसिंह सरस्वती श्रीगुरुदत्ता